सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। सर्वं भगवतः लीला। कदाचित् पण्डितपूर्णः वल्लभदीक्षितः तत्पुत्रः श्रीधरहर्गे महाराजः च तीर्थयात्रां कुर्वन्तौ राजमहेन्द्रवरपत्तनम् आगतवन्तौ। तस्य नगरस्य प्राप्तिसमये रात्रिः जाता आसीत्। अतः तौ रात्रौ विश्रम्य प्रातः उत्थाय स्नानाय गोदावरीनदीतीरं गतवन्तौ। गमनमार्गे ताभ्यां नगरस्य परिशीलनम् अपि कृतम्। नगरं सुखसम्पन्नं दृष्टम्। गोदावरीतीरं निर्मलं प्रशान्तं मनोहरं च आसीत्। एतत् सर्वं दृष्ट्वा वल्लभदीक्षितः सङ्कल्पितवान् यत् मया अत्र 7 दिनानि भागवतपारायणं कथाश्रावणं च करणीयं। तदवसरे सर्वजातिबान्धवानामपि भोजनव्यवस्था प्रतिदिनं प्रचलेत् इति। यदा सः स्वस्य इच्छां पुत्रं श्रावितवान् तदा पुत्रः श्रीधरमहाराजः अवदत्, अहं नगरप्रमुखान् एतं विषयं वदिष्यामि, सर्वेषां साहाय्येन एतत् कार्यं प्रचलतु इति। ततः सः नगरस्य धनिकान् वणिजः च मेलयित्वा वल्लभदीक्षितवर्यस्य सङ्कल्पं श्रावयित्वा भवद्भिः 7 दिनानि यावत् अन्नवस्त्रताम्बूल दक्षिणादि सामग्रीणां व्यवस्था करणीया। एतदर्थं यः व्ययः जायेत सः 7 दिनानाम् अनन्तरं प्रत्यर्पयिष्यते इति निवेदितवान्। अदृष्टपूर्वे जने अधिकं विश्वासं कर्तुम् अनिच्छन्तः वणिजः उक्तवन्तः, क्षन्तव्याः वयम्, एतस्मिन् नगरे तावत्यः सामग्र्यः एव न सन्ति इति। एतत् ज्ञात्वा अपि वल्लभदीक्षितः अधीरः न जातः। भगवतः इच्छा यथा अस्ति तथा भविष्यति इति निर्णीय सः गोदावरीनद्यां स्नात्वा भागवतपारायणं करिष्ये, 7 दिनपर्यन्तं चातुर्वर्णीयान् भोजयिष्ये इति सङ्कल्पम् उच्चार्य पारायणस्य प्रारम्भम् अपि कृतवान्। तस्मिन्नेव दिने भगवान् रामः, लक्ष्मणः, हनुमान् च रामबिहारी, लक्ष्मणबिहारी, हनुमद्दासः इत्येतानि नामानि धृत्वा तस्मिन् नगरे महान्तम् आपणं स्थापितवन्तः। श्रीधरमहाराजः भागवतपारायणम् आरब्धवान्। जनानाम् उपवेशनार्थं महामण्डपः एव निर्मितः आसीत्। विशाला पाकशाला अपि निर्मिता आसीत्। प्रतिदिनं सहस्रशः जनाः भोजनम् अकुर्वन्। 7 दिनानि यावत् उत्तमरीत्या भागवतप्रवचनकार्यक्रमः प्रवृत्तः। जनाः सन्तृप्ताः जाताः। अतः दक्षिणारूपेण प्रभूतं धनम् अर्पितं तैः। अष्टमे प्रातः श्रीधरमहाराजः धनं दातुं रामबिहार्यादीनाम् आपणसमीपं गतवान्। तत्र ते न आसन्। यत् प्राप्तव्यम् आसीत् तत् प्राप्तम् अस्ति अस्माभिः इति उक्त्वा ते ह्यः रात्रौ एव निर्गताः इति अवदन् अन्ये आपणिकाः। सर्वं भगवतः लीला इति स्वगतम् अवदत् श्रीधरमहाराजः।